ओम श्रौत्रार्हन्ति जनैरूण्यैर्महर्षिभिर्हृदिबन्धोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते चुरादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 17 पाठः गतपाठः प्रवृत्तः। अस्मिन् 17 पाठे तत्र आदौ वयं गजमार्ज शब्दार्थौ इत्येतौ धातू पठितवन्तः। तदनन्तरं मर्च इत्यपि शब्दार्थकः धातुः पठितः। ततः घृप्रस्रवणे श्रावणे इत्येके, तदनन्तरं पचिविस्तारवचने तिजनिशाने कृतसंशब्दने एते धातवः पठिताः। कृतसंशब्दने इति धातोः सन्दर्भे तत्र उपधायाश्च इति विशेषोऽपि दृष्टः। तत्र धातोः उपधाभूतस्य ऋत इति स्यात् इति सूत्रस्य अर्थः दृष्टः। कीर्तयति इत्यादीनि रूपाणि दृष्टानि। लुङि अपि तत्र ऋत्वपक्षे अचीकृतत्, तदभावपक्षे अचिकीर्तत् इति रूपद्वयम् अस्माभिः निर्मितं दृष्टम्। ततश्च तत्र अग्रे अग्रिमः धातुः पठितः वर्धच्छेदनपूर्णयोः। तदनन्तरं कुबि आच्छादने इति धातुः नैव सत्यं कुबि आच्छादने इति पठितः। अस्य पाठभेददृष्ट्या कुभि आच्छादनार्थकः धातुः अपरः कश्चन अस्माभिः अत्र पठ्यमानः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। अचीकृतदिति उपधायाः ऋत्वे कृत इत्यस्य द्वित्वे उरदत्वे लघुपरतया सन्वत्वात् इत्वे सन्वत्वात् इत्वे दीर्घो लघुः इति दीर्घ इति भावः। ऋत्वाभावपक्षे आह अचिकीर्तदिति ऋत इत्वे रपरत्वे उपधायाञ्च इति दीर्घे कीर्त इत्यस्य द्वित्वे हलादिशेषे अभ्यासहरस्वे कुत्वमिति भावः। लघुपरकत्वाभावेन सन्वद्भावविषयत्वाभावान् नाभ्यासदीर्घः इति अस्य अस्माभिः अर्थः दृष्टः। नाम एतावत् पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे स्पृष्टः। अधुना तावत् तत्र यः धातुः अस्माभिः आरब्धः सः अग्रे पठनीयः वर्तते। अयं 17 पाठः अस्मत्क्रमे प्रवृत्तः अभूत्। अधुना तावत् प्रकरणस्यास्य चुरादिप्रकरणस्यास्य अस्मत्क्रमे 18 पाठः आरब्धो भवति। तत्र 18 अस्मिन् पाठे कुभि इति धातोः लुट आरभ्य रूपाणि सर्वाण्यपि अस्माभिः वक्तव्यानि सन्ति। तत्र लुटि परस्मैपदपक्षे कुम्भयिता कुम्भयितारौ कुम्भयितारः कुम्भयितासि कुम्भयितास्थः कुम्भयितास्था कुम्भयितास्मि कुम्भयितास्वः कुम्भयितास्मः। आत्मनेपदपक्षे कुम्भयिता कुम्भयितारौ कुम्भयितारः कुम्भयितासे कुम्भयितासाथे कुम्भयिताध्वे कुम्भयिताहे कुम्भयितास्वहे कुम्भयितास्महे। लृटि परस्मैपदपक्षे कुम्भयिष्यति कुम्भयिष्यतः कुम्भयिष्यन्ति कुम्भयिष्यसि कुम्भयिष्यत्थः कुम्भयिष्यथा कुम्भयिष्यामि कुम्भयिष्यावः कुम्भयिष्यामः।
आत्मनेपदपक्षे कुम्भयिष्यते कुम्भयिष्येते कुम्भयिष्यन्ते कुम्भयिष्यसे कुम्भयिष्येथे कुम्भयिष्यध्वे कुम्भयिष्ये कुम्भयिष्यावहे कुम्भयिष्यामहे। ततः लोटि परस्मैपदपक्षे कुम्भयतु कुम्भयतात् कुम्भयतां कुम्भयन्तु कुम्भय कुम्भयतात् कुम्भयतां कुम्भयत कुम्भयानि कुम्भयाव कुम्भयाम। आत्मनेपदपक्षे कुम्भयतां कुम्भयेतां कुम्भयन्तां कुम्भयस्व कुम्भयेथां कुम्भयध्वं कुम्भयै कुम्भयावहै कुम्भयामहै। ततः लङि परस्मैपदपक्षे अकुम्भयत् अकुम्भयताम् अकुम्भयन् अकुम्भयः अकुम्भयतम् अकुम्भयत अकुम्भयम् अकुम्भयाव अकुम्भयाम। आत्मनेपदपक्षे अकुम्भयत अकुम्भयेताम् अकुम्भयन्त अकुम्भयथाः अकुम्भयेथाम् अकुम्भयध्वम् अकुम्भये अकुम्भयावहि अकुम्भयामहि। ततः विधिलिङ्गि परस्मैपदपक्षे कुम्भयेत् कुम्भयेतां कुम्भयेयुः कुम्भयेः कुम्भयेतं कुम्भयेत कुम्भयेयं कुम्भयेव कुम्भयेम। आत्मनेपदपक्षे कुम्भयेत कुम्भयेयातां कुम्भयेरन् कुम्भयेथाः कुम्भयेयाथां कुम्भयेध्वं कुम्भयेय कुम्भयेवहि कुम्भयेमहि। ततः आशीर्लिङ्गि परस्मैपदपक्षे कुम्भ्यात् कुम्भ्यास्तां कुम्भ्यासुः कुम्भ्याः कुम्भ्यास्तं कुम्भ्यास्ता कुम्भ्यासं कुम्भ्यास्व कुम्भ्यास्म। आत्मनेपदपक्षे कुम्भयिषीष्ट कुम्भयिषीयास्तां कुम्भयिषीरन् कुम्भयिषीष्ठाः कुम्भयिषीयास्थां कुम्भयिषीढ्वं कुम्भयिषीय कुम्भयिषीवहि कुम्भयिषीमहि। लुङि परस्मैपदपक्षे अचुकुम्भत् अचुकुम्भताम् अचुकुम्भन् अचुकुम्भः अचुकुम्भतम् अचुकुम्भत अचुकुम्भम् अचुकुम्भाव अचुकुम्भाम। आत्मनेपदपक्षे अचुकुम्भत अचुकुम्भेताम् अचुकुम्भन्त अचुकुम्भथाः अचुकुम्भेथाम् अचुकुम्भध्वम् अचुकुम्भे अचुकुम्भावहि अचुकुम्भामहि। लृङि परस्मैपदपक्षे अकुम्भयिष्यत् अकुम्भयिष्यताम् अकुम्भयिष्यन् अकुम्भयिष्यः अकुम्भयिष्यतम् अकुम्भयिष्यत अकुम्भयिष्यम् अकुम्भयिष्याव अकुम्भयिष्याम। आत्मनेपदपक्षे अकुम्भयिष्यत अकुम्भयिष्येताम् अकुम्भयिष्यन्त अकुम्भयिष्यथाः अकुम्भयिष्येथाम् अकुम्भयिष्यध्वम् अकुम्भयिष्ये अकुम्भयिष्यावहि अकुम्भयिष्यामहि। ततः लटि परस्मैपदपक्षे कुम्भति कुम्भतः कुम्भन्ति कुम्भसि कुम्भत्थः कुम्भथ कुम्भामि कुम्भावः कुम्भामः। आत्मनेपदपक्षे चुकुम्भ चुकुम्भतुः चुकुम्भुः चुकुम्भिथ चुकुम्भथुः चुकुम्भ चुकुम्भ चुकुम्भिव चुकुम्भिम। ततः लुटि इति लिटि उक्तानि। इदानीं लुटि कुम्भिता कुम्भितारो कुम्भितारः कुम्भितासि कुम्भितास्थः कुम्भितास्थः कुम्भितास्मि कुम्भितास्वः कुम्भितास्मः। लृटि कुम्भिष्यति कुम्भिष्यतः कुम्भिष्यन्ति कुम्भिष्यसि कुम्भिष्यत्थः कुम्भिष्यथ कुम्भिष्यामि कुम्भिष्यावः कुम्भिष्यामः। लोटि कुम्भतु कुम्भतात् कुम्भतां कुम्भन्तु कुम्भकुम्भतात् कुम्भतं कुम्भत कुम्भानि कुम्भाव कुम्भाम। लङि अकुम्भत् अकुम्भताम् अकुम्भन् अकुम्भः अकुम्भतम् अकुम्भत अकुम्भम् अकुम्भाव अकुम्भाम। विधिलिङि कुम्भेत् कुम्भेतां कुम्भेयुः कुम्भेः कुम्भेतं कुम्भेत कुम्भेयं कुम्भेव कुम्भेम। आशीर्लिङि कुम्भ्यात् कुम्भ्यास्तां कुम्भ्यासुः कुम्भ्याः कुम्भ्यास्तं कुम्भ्यास्ता कुम्भ्यासं कुम्भ्यास्व कुम्भ्यास्म। लुङि अकुम्भीत् अकुम्भिष्टाम् अकुम्भिषुः अकुम्भीः अकुम्भिष्टम् अकुम्भिष्टा अकुम्भिषम् अकुम्भिष्व अकुम्भिष्म। लृङि अकुम्भिष्यत् अकुम्भिष्यताम् अकुम्भिष्यन् अकुम्भिष्यः अकुम्भिष्यतम् अकुम्भिष्यत अकुम्भिष्यम् अकुम्भिष्याव अकुम्भिष्याम। इति इमानि रूपाणि अस्य धातोः भवन्ति। इदानीम् अग्रे पश्यामः मूले तत्र लुबितुबि अदर्शने अर्दने इत्येके अर्दनार्थश्च पूर्वं दृष्टः अस्ति। अर्दनं किं भवति इति पूर्वं दृष्टम् अस्ति। अस्तु धातुद्वयमपि इदित् वर्तते अतः अणिचः पाक्षिकत्वम् अत्र द्रष्टव्यम्। आदौ लुबि इत्यस्य रूपाणि वदामः। अण्यन्तः लुम्बि इति धातुः भवति तस्य परस्मैपदपक्षे
लटि लुम्बयति लुम्बयतः लुम्बयन्ति लुम्बयसि लुम्बयत्थः लुम्बयथ लुम्बयामि लुम्बयावः लुम्बयामः। आत्मनेपदपक्षे लुम्बयते लुम्बयेते लुम्बयन्ते लुम्बयसे लुम्बयेथे लुम्बयध्वे लुम्बये लुम्बयावहे लुम्बयामहे। लिटि परस्मैपदपक्षे लुम्बयाञ्चकार लुम्बयाञ्चक्रतुः लुम्बयाञ्चक्रुः लुम्बयाञ्चकर्थ लुम्बयाञ्चकृथुः लुम्बयाञ्चक्र लुम्बयाञ्चकार लुम्बयाञ्चकर लुम्बयाञ्चकृव लुम्बयाञ्चकृम। भुवः अनुप्रयोगे लुम्बयां बभूव लुम्बयां बभूवतुः लुम्बयां बभूवुः लुम्बयां बभूविथ लुम्बयां बभूवथुः लुम्बयां बभूव लुम्बयां बभूव लुम्बयां बभूविव लुम्बयां बभूविम। असः अनुप्रयोगे लुम्बयामास लुम्बयामासतुः लुम्बयामासुः लुम्बयामासिथ लुम्बयामासथुः लुम्बयामास लुम्बयामास लुम्बयामासिव लुम्बयामासिम। ततः आत्मनेपदपक्षे लुम्बयाञ्चकार लुम्बयाञ्चक्रतुः लुम्बयाञ्चक्रुः नैव लुम्बयाञ्चक्रे लुम्बयाञ्चक्राते लुम्बयाञ्चक्रिरे लुम्बयाञ्चकृषे लुम्बयाञ्चक्राथे लुम्बयाञ्चकृढ्वे लुम्बयाञ्चक्रे लुम्बयाञ्चक्रुवहे लुम्बयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे लुम्बयिता लुम्बयितारौ लुम्बयितारः लुम्बयितासि लुम्बयितास्थः लुम्बयितास्थ लुम्बयितास्मि लुम्बयितास्वः लुम्बयितास्मः। ततः लुटि आत्मनेपदपक्षे लुम्बयिता लुम्बयितारौ लुम्बयितारः लुम्बयितासे लुम्बयितासाथे लुम्बयिताध्वे लुम्बयिताहे लुम्बयितास्वहे लुम्बयितास्महे। ततः लृटि परस्मैपदपक्षे लुम्बयिष्यति लुम्बयिष्यतः लुम्बयिष्यन्ति लुम्बयिष्यसि लुम्बयिष्यथः लुम्बयिष्यथ लुम्बयिष्यामि लुम्बयिष्यावः लुम्बयिष्यामः। आत्मनेपदपक्षे लुम्बयिष्यते लुम्बयिष्येते लुम्बयिष्यन्ते लुम्बयिष्यसे लुम्बयिष्येथे लुम्बयिष्यध्वे लुम्बयिष्ये लुम्बयिष्यावहे लुम्बयिष्यामहे। ततः लोटि परस्मैपदपक्षे लुम्बयतु लुम्बयतात् लुम्बयतां लुम्बयन्तु लुम्बय लुम्बयतात् लुम्बयतं लुम्बयत लुम्बयानि लुम्बयाव लुम्बयाम। आत्मनेपदपक्षे लुम्बयतां लुम्बयेतां लुम्बयन्तां लुम्बयस्व लुम्बयेथां लुम्बयध्वं लुम्बयै लुम्बयावहै लुम्बयामहै। ततः लुङि परस्मैपदपक्षे लङि परस्मैपदपक्षे अलुम्बयत् अलुम्बयताम् अलुम्बयन् अलुम्बयः अलुम्बयतम् अलुम्बयत अलुम्बयम् अलुम्बयाव अलुम्बयाम। आत्मनेपदपक्षे अलुम्बयत अलुम्बयेताम् अलुम्बयन्त अलुम्बयथाः अलुम्बयेथाम् अलुम्बयध्वम् अलुम्बये अलुम्बयावहि अलुम्बयामहि। ततः विधिलिङि परस्मैपदपक्षे लुम्बयेत् लुम्बयेतां लुम्बयेयुः लुम्बयेः लुम्बयेतं लुम्बयेत लुम्बयेयं लुम्बयेव लुम्बयेम। आत्मनेपदपक्षे लुम्बयेत लुम्बयेयातां लुम्बयेरन् लुम्बयेथाः लुम्बयेयाथां लुम्बयेध्वं लुम्बयेय लुम्बयेवहि लुम्बयेमहि। ततः आशीलिङि परस्मैपदपक्षे लुम्ब्यात् लुम्ब्यास्तां लुम्ब्यासुः लुम्ब्याः लुम्ब्यास्तं लुम्ब्यास्त लुम्ब्यासं लुम्ब्यास्व लुम्ब्यास्म। आत्मनेपदपक्षे लुम्बयिषीष्ट लुम्बयिषीयास्तां लुम्बयिषीरन् लुम्बयिषीष्ठाः लुम्बयिषीयास्थां लुम्बयिषीध्वं लुम्बयिषीय लुम्बयिषीवहि लुम्बयिषीमहि। ततः लुङि परस्मैपदपक्षे अलुलुम्बत् अलुलुम्बताम् अलुलुम्बन् अलुलुम्बः अलुलुम्बतम् अलुलुम्बत अलुलुम्बम् अलुलुम्बाव अलुलुम्बाम। आत्मनेपदपक्षे अलुलुम्बत अलुलुम्बेताम् अलुलुम्बन्त अलुलुम्बथाः अलुलुम्बेथाम् अलुलुम्बध्वम् अलुलुम्बे अलुलुम्बावहि अलुलुम्बामहि। लृङि परस्मैपदपक्षे अलुम्बयिष्यत् अलुम्बयिष्यताम् अलुम्बयिष्यन् अलुम्बयिष्यः अलुम्बयिष्यतम् अलुम्बयिष्यत अलुम्बयिष्यम् अलुम्बयिष्याव अलुम्बयिष्याम। निजभावपक्षे लटि लुम्बति लुम्बतः लुम्बन्ति लुम्बसि लुम्बथः लुम्बथ लुम्बामि लुम्बावः लुम्बामः। लिटि लुलुम्ब लुलुम्बतुः लुलुम्बुः लुलुम्बिथ लुलुम्बथुः लुलुम्ब लुलुम्ब लुलुम्बिव लुलुम्बिम। लुटि लुम्बिता लुम्बितारौ लुम्बितारः लुम्बितासि लुम्बितास्थः लुम्बितास्थ लुम्बितास्मि लुम्बितास्वः लुम्बितास्मः। लृटि लुम्बिष्यति लुम्बिष्यतः लुम्बिष्यन्ति लुम्बिष्यसि लुम्बिष्यथः लुम्बिष्यथ लुम्बिष्यामि लुम्बिष्यावः लुम्बिष्यामः।
लोटी लुम्बतु लुम्बतात लुम्बतां लुम्बन्तु लुम्ब लुम्बतात लुम्बतं लुम्बता लुम्बानि लुम्बाव लुम्बाम लङि अलुम्बत् अलुम्बताम् अलुम्बन् अलुम्बः अलुम्बतम् अलुम्बता अलुम्बम् अलुम्बाव अलुम्बाम विधिलिङि लुम्बेत् लुम्बेतां लुम्बेयुः लुम्बेः लुम्बेतं लुम्बेत लुम्बेयं लुम्बेव लुम्बेम आशिलिङि लुम्ब्यात् लुम्ब्यास्तां लुम्ब्यासुः लुम्ब्याः लुम्ब्यास्तं लुम्ब्यास्ता लुम्ब्यासं लुम्ब्यास्व लुम्ब्यास्म लुङि अलुम्बीत् अलुम्बिष्टाम् अलुम्बिषुः अलुम्बीः अलुम्बिष्टम् अलुम्बिष्टा अलुम्बिषम् अलुम्बिष्व अलुम्बिष्म लृङि अलुम्बिष्यत् अलुम्बिष्यताम् अलुम्बिष्यन् अलुम्बिष्यः अलुम्बिष्यतम् अलुम्बिष्यत अलुम्बिष्यम् अलुम्बिष्याव अलुम्बिष्याम ततः आम् तत्र अग्रिमः धातुः तुबि इति अस्ति अस्मिन्नेव अदर्शनार्थके एव अर्दने वा अतः तस्य रूपाणि वदामः अत्रापि नुमीणिचि च तुम्बि इति धातुः भवति तस्य लटिपरस्मैपदपक्षे तुम्बयति तुम्बयतः तुम्बयन्ति तुम्बयसि तुम्बयथः तुम्बयथ तुम्बयामि तुम्बयावः तुम्बयामः आत्मनेपदपक्षे तुम्बयते तुम्बयेते तुम्बयन्ते तुम्बयसे तुम्बयेथे तुम्बयध्वे तुम्बये तुम्बयावहे तुम्बयामहे ततः लिटिपरस्मैपदपक्षे तुम्बयाञ्चकार तुम्बयाञ्चक्रतुः तुम्बयाञ्चक्रुः तुम्बयाञ्चकर्थ तुम्बयाञ्चक्रथुः तुम्बयाञ्चक्र तुम्बयाञ्चकार तुम्बयाञ्चकर तुम्बयाञ्चकृव तुम्बयाञ्चकृम भुवः अनुप्रयोगे तुम्बयां बभूव तुम्बयां बभूवतुः तुम्बयां बभूवुः तुम्बयां बभूविथ तुम्बयां बभूवथुः तुम्बयां बभूव तुम्बयां बभूव तुम्बयां बभूविव तुम्बयां बभूविम असः अनुप्रयोगे तुम्बयामास तुम्बयामासतुः तुम्बयामासुः तुम्बयामासिथ तुम्बयामासथुः तुम्बयामास तुम्बयामास तुम्बयामासिव तुम्बयामासिम तदनन्तरं लुटिपरस्मैपदपक्षे तुम्बयिता तुम्बयितारौ तुम्बयितारः तुम्बयितासि तुम्बयिता नैव आत्मनेपदपक्षे लिटि तु नोक्तानि तानि अपि वदामि तुम्बयाञ्चक्रे तुम्बयाञ्चक्राते तुम्बयाञ्चक्रिरे तुम्बयाञ्चकृषे तुम्बयाञ्चक्राथे तुम्बयाञ्चकृड्वे तुम्बयाञ्चक्रे तुम्बयाञ्चकृवहे तुम्बयाञ्चकृमहे तदनन्तरम् अग्रे भवति लुट् तस्य परस्मैपदे तुम्बयिता तुम्बयितारौ तुम्बयितारः तुम्बयितासि तुम्बयितास्थः तुम्बयितास्मः तुम्बयितासि तुम्बयितास्थः तुम्बयितास्था तुम्बयितास्मि तुम्बयितास्वः तुम्बयितास्मः आत्मनेपदपक्षे तुम्बयिता तुम्बयितारौ तुम्बयितारः तुम्बयितासे तुम्बयितासाथे तुम्बयिताध्वे तुम्बयिताहे तुम्बयितास्वहे तुम्बयितास्महे लृटिपरस्मैपदपक्षे तुम्बयिष्यति तुम्बयिष्यतः तुम्बयिष्यन्ति तुम्बयिष्यसि तुम्बयिष्यथः तुम्बयिष्यथ तुम्बयिष्यामि तुम्बयिष्यावः तुम्बयिष्यामः आत्मनेपदपक्षे तुम्बयिष्यते तुम्बयिष्येते तुम्बयिष्यन्ते तुम्बयिष्यसे तुम्बयिष्येथे तुम्बयिष्यध्वे तुम्बयिष्ये तुम्बयिष्यावहे तुम्बयिष्यामहे ततः लोटिपरस्मैपदपक्षे तुम्बयतु तुम्बयतात् तुम्बयतां तुम्बयन्तु तुम्बय तुम्बयतात् तुम्बयतं तुम्बयत तुम्बयानि तुम्बयाव तुम्बयाम आत्मनेपदपक्षे तुम्बयतां तुम्बयेतां तुम्बयन्तां तुम्बयस्व तुम्बयेथां तुम्बयध्वं तुम्बयै तुम्बयावहै तुम्बयामहै ततः लङि परस्मैपदपक्षे अतुम्बयत् अतुम्बयताम् अतुम्बयन् अतुम्बयः अतुम्बयतम् अतुम्बयत अतुम्बयम् अतुम्बयाव अतुम्बयाम आत्मनेपदपक्षे अतुम्बयत अतुम्बयेताम् अतुम्बयन्त अतुम्बयथाः अतुम्बयेथाम् अतुम्बयध्वम् अतुम्बये अतुम्बयावहि अतुम्बयामहि ततः विधिलिङि परस्मैपदपक्षे तुम्बयेत् तुम्बयेतां तुम्बयेयुः तुम्बयेः तुम्बयेतं तुम्बयेत तुम्बयेयं तुम्बयेव तुम्बयेम आत्मनेपदपक्षे तुम्बयेत तुम्बयेयातां तुम्बयेरन् तुम्बयेथाः तुम्बयेयाथां तुम्बयेध्वं तुम्बयेय तुम्बयेवहि तुम्बयेमहि ततः आशीलिङि परस्मैपदपक्षे तुम्ब्यात् तुम्ब्यास्तां तुम्ब्यासुः तुम्ब्याः तुम्ब्यास्तं तुम्ब्यास्ता तुम्ब्यासं तुम्ब्यास्व तुम्ब्यास्म आत्मनेपदपक्षे तुम्बयिषीष्ठ तुम्बयिषीयास्तां तुम्बयिषीरन् तुम्बयिषीष्ठाः तुम्बयिषीयास्थां तुम्बयिषीढ्वं तुम्बयिषीय तुम्बयिषीवहि तुम्बयिषीमहि ततः लुङि
परस्मैपदपक्षे अतुतुम्बत् अतुतुम्बताम् अतुतुम्बन् अतुतुम्बः अतुतुम्बतम् अतुतुम्बत अतुतुम्बम् अतुतुम्बाव अतुतुम्बाम आत्मनेपदपक्षे अतुतुम्बत अतुतुम्बेताम् अतुतुम्बन्त अतुतुम्बथाः अतुतुम्बेथाम् अतुतुम्बध्वम् अतुतुम्बे अतुतुम्बावहि अतुतुम्बामहि। ततः लृटि परस्मैपदपक्षे अतुम्बयिष्यत् अतुम्बयिष्यताम् अतुम्बयिष्यन् अतुम्बयिष्यः अतुम्बयिष्यतम् अतुम्बयिष्यत अतुम्बयिष्यम् अतुम्बयिष्याव अतुम्बयिष्याम आत्मनेपदपक्षे अतुम्बयिष्यत अतुम्बयिष्येताम् अतुम्बयिष्यन्त अतुम्बयिष्यथाः अतुम्बयिष्येथाम् अतुम्बयिष्यध्वम् अतुम्बयिष्ये अतुम्बयिष्यावहि अतुम्बयिष्यामहि। ततः लटि परस्मैपदपक्षे तुम्बति तुम्बतः नैव अणिजभावे लटि इति अणिजभावे लडादिषु रूपाणि तत्र लटि तुम्बति तुम्बतः तुम्बन्ति तुम्बसि तुम्बथः तुम्बथ तुम्बामि तुम्बावः तुम्बामः लुटि नैव लिटि तुतुम्ब तुतुम्बतुः तुतुम्बुः तुतुम्बिथ तुतुम्बथुः तुतुम्ब तुतुम्ब तुतुम्बिव तुतुम्बिम लुटि तुम्बिता तुम्बितारौ तुम्बितारः तुम्बितासि तुम्बितास्थः तुम्बितास्थः तुम्बितास्मि तुम्बितास्वः तुम्बितास्मः लृटि तुम्बिष्यति तुम्बिष्यतः तुम्बिष्यन्ति तुम्बिष्यसि तुम्बिष्यथः तुम्बिष्यथः तुम्बिष्यामि तुम्बिष्यावः तुम्बिष्यामः लोटि तुम्बतु तुम्बतात तुम्बतां तुम्बन्तु तुम्बतात तुम्बतं तुम्बत तुम्बानि तुम्बाव तुम्बाम लङि अतुम्बत् अतुम्बताम् अतुम्बन् अतुम्बः अतुम्बतम् अतुम्बत अतुम्बम् अतुम्बाव अतुम्बाम विधिलिङि तुम्बेत् तुम्बेतां तुम्बेयुः तुम्बेः तुम्बेतं तुम्बेत तुम्बेयं तुम्बेव तुम्बेम आशिलिङि तुम्ब्यात् तुम्ब्यास्तां तुम्ब्यासुः तुम्ब्याः तुम्ब्यास्तं तुम्ब्यास्ता तुम्ब्यासं तुम्ब्यास्व तुम्ब्यास्म लुङि अतुम्बीत् अतुम्बिष्टाम् अतुम्बिषुः अतुम्बीः अतुम्बिष्टम् अतुम्बिष्ट अतुम्बिषम् अतुम्बिष्व अतुम्बिष्म लृङि अतुम्बिष्यत् अतुम्बिष्यताम् अतुम्बिष्यन् अतुम्बिष्यः अतुम्बिष्यतम् अतुम्बिष्यत अतुम्बिष्यम् अतुम्बिष्याव अतुम्बिष्याम इति इमानि रूपाणि अस्य धातोः भवन्ति। अग्रे धातुः दृश्यते ह्लप व्यक्तायां वाचि क्लप इत्येके इत्यपि अस्ति पाठभेदः अस्ति। अस्तु ह्लप इति पक्षे वदामः अत्र णिचि सति उपधावृद्धौ च सत्यां ह्लापि इति धातुः भवति। अतः अस्य लटि परस्मैपदपक्षे ह्लापयति ह्लापयतः ह्लापयन्ति ह्लापयसि ह्लापयथः ह्लापयथ ह्लापयामि ह्लापयावः ह्लापयामः आत्मनेपदपक्षे ह्लापयते ह्लापयेते ह्लापयन्ते ह्लापयसे ह्लापयेथे ह्लापयध्वे ह्लापये ह्लापयावहे ह्लापयामहे लिटि परस्मैपदपक्षे ह्लापयाञ्चकार ह्लापयाञ्चक्रतुः ह्लापयाञ्चक्रुः ह्लापयान् चकर्थ ह्लापयाञ्चक्रथुः ह्लापयाञ्चक्र ह्लापयाञ्चकार ह्लापयाञ्चकर ह्लापयाञ्चकृव ह्लापयाञ्चकृम भुवः अनुप्रयोगे ह्लापयां बभूव ह्लापयां बभूवतुः ह्लापयां बभूवुः ह्लापयां बभूविथ ह्लापयां बभूवथुः ह्लापयां बभूव ह्लापयां बभूव ह्लापयां बभूविव ह्लापयां बभूविम असः अनुप्रयोगे ह्लापयामास ह्लापयामासतुः ह्लापयामासुः ह्लापयामासिथ ह्लापयामासथुः ह्लापयामास ह्लापयामास ह्लापयामासिव ह्लापयामासिम भुवः अनुप्रयोगे ह्लापयां बभूव ह्लापयां बभूवतुः ह्लापयां बभूवुः ह्लापयां बभूविथ ह्लापयां बभूवथुः ह्लापयां बभूव ह्लापयां बभूव ह्लापयां बभूविव ह्लापयां बभूविम असः अनुप्रयोगे ह्लापयामास ह्लापयामासतुः ह्लापयामासुः ह्लापयामासिथ ह्लापयामासथुः ह्लापयामास ह्लापयामास ह्लापयामासिव ह्लापयामासिम ततः लुटि परस्मैपदपक्षे ह्लापयिता ह्लापयितारौ ह्लापयितारः ह्लापयितासि ह्लापयितास्थः ह्लापयितास्थ ह्लापयितास्मि ह्लापयितास्वः ह्लापयितास्मः ततः आत्मनेपदपक्षे ह्लापयिता ह्लापयितारौ ह्लापयितारः ह्लापयितासे ह्लापयितासाथे ह्लापयिताध्वे ह्लापयिताहे ह्लापयितास्वहे ह्लापयितास्महे ततः लृटि परस्मैपदपक्षे ह्लापयिष्यति ह्लापयिष्यतः ह्लापयिष्यन्ति ह्लापयिष्यसि ह्लापयिष्यथः ह्लापयिष्यथ
ह्लापयिष्यामि ह्लापयिष्यावः ह्लापयिष्यामः आत्मनेपदपक्षे ह्लापयिष्यते ह्लापयिष्येते ह्लापयिष्यन्ते ह्लापयिष्यसे ह्लापयिष्येथे ह्लापयिष्यध्वे ह्लापयिष्ये ह्लापयिष्यावहे ह्लापयिष्यामहे। तदनन्तरं लोटिपरस्मैपदपक्षे ह्लापयतु ह्लापयतात् ह्लापयतां ह्लापयन्तु ह्लापयता ह्लापय नैव आम् ह्लापय ह्लापयतात् ह्लापयतं ह्लापयत ह्लापये ह्लापयानि ह्लापयाव ह्लापयाम। आत्मनेपदपक्षे ह्लापयतां ह्लापयेतां ह्लापयन्तां ह्लापयस्व ह्लापयेथां ह्लापयध्वं ह्लापयै ह्लापयावहै ह्लापयामहै। लङिपरस्मैपदपक्षे ह्लापय अह्लापयत् अह्लापयताम् अह्लापयन् अह्लापयः अह्लापयतम् अह्लापयत अह्लापयम् अह्लापयाव अह्लापयाम। आत्मनेपदपक्षे अह्लापयत अह्लापयेताम् अह्लापयन्त अह्लापयथाः अह्लापयेथाम् अह्लापयध्वम् अह्लापये अह्लापयावहि अह्लापयामहि। तदनन्तरं विधिलिङ्गिपरस्मैपदपक्षे ह्लापयेत् ह्लापयेयातां ह्लापयेरन् ह्लापयेथाः ह्लापयेयात् नैव ह्लापयेत् ह्लापयेतां ह्लापयेयुः ह्लापयेत् ह्लापयेः ह्लापयेतं ह्लापयेत ह्लापयेयं ह्लापयेव ह्लापयेम। आत्मनेपदपक्षे ह्लापयेत ह्लापयेयातां ह्लापयेरन् ह्लापयेथाः ह्लापयेयाथां ह्लापयेध्वम् ह्लापयेय ह्लापयेवहि ह्लापयेमहि। ततः आशीलिङ्गिपरस्मैपदपक्षे ह्लाप्यात् ह्लाप्यास्तां ह्लाप्यासुः ह्लाप्याः ह्लाप्यास्तं ह्लाप्यास्ता ह्लाप्यासं ह्लाप्यास्व ह्लाप्यास्म। आत्मनेपदपक्षे ह्लापयिषीष्ट ह्लापयिषीयास्तां ह्लापयिषीरन् ह्लापयिषीष्ठाः ह्लापयिषीयास्थां ह्लापयिषीढ्वं ह्लापयिषीय ह्लापयिषीवहि ह्लापयिषीमहि। तदनन्तरं लुङि परस्मैपदपक्षे अधिह्लपत् अधिह्लपताम् अधिह्लपन् अधिह्लपः अधिह्लपतम् अधिह्लपत अधिह्लपम् अधिह्लपाव अधिह्पल अधिह्लपाम। आत्मनेपदपक्षे अधिह्लपत अधिह्लपेताम् अधिह्लपन्त अधिह्लपथाः अधिह्लपेथाम् अधिह्लपध्वम् अधिह्लपे अधिह्लपावहि अधिह्लपामहि। ततः लृङिपरस्मैपदपक्षे अह्लापयिष्यत् अह्लापयिष्यताम् अह्लापयिष्यन् अह्लापयिष्यः अह्लापयिष्यतम् अह्लापयिष्यत अह्लापयिष्यम् अह्लापयिष्याव अह्लापयिष्याम। आत्मनेपदपक्षे अह्लापयिष्यत अह्लापयिष्येताम् अह्लापयिष्यन्त अह्लापयिष्यथाः अह्लापयिष्येथाम् अह्लापयिष्यध्वम् अह्लापयिष्ये अह्लापयिष्यावहि अह्लापयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति। अग्रे उच्यते क्लप इत्येके नाम केचन एतं धातुं क्लप एवं रूपेणापि पठन्ति तथा चेत् णिचि उपधायां वृद्धौ उपधावृद्धौ च क्लापि इति धातुः अत्र ण्यन्तः भवति। तस्य लटिपरस्मैपदपक्षे तत्र क्लापयति क्लापयतः क्लापयन्ति क्लापयसि क्लापयथः क्लापयथ क्लापयामि क्लापयावः क्लापयामः। आत्मनेपदपक्षे क्लापयते क्लापयेते क्लापयन्ते क्लापयसे क्लापयेथे क्लापयध्वे क्लापये क्लापयावहे क्लापयामहे। ततः लिटिपरस्मैपदपक्षे क्लापयाञ्चकार क्लापयाञ्चक्रतुः क्लापयाञ्चक्रुः क्लापयाञ्चकर्थ क्लापयाञ्चक्रतुः क्लापयाञ्चक्र क्लापयाञ्चकार क्लापयाञ्चकर क्लापयाञ्चकृव क्लापयाञ्चकृम भुवः अनुप्रयोगे क्लापयां बभूव क्लापयां बभूवतुः क्लापयां बभूवुः क्लापयां बभूविथ क्लापयां बभूवथुः क्लापयां बभूव क्लापयां बभूव क्लापयां बभूविव क्लापयां बभूविम। असः अनुप्रयोगे क्लापयामास क्लापयामासतुः क्लापयामासुः क्लापयामासिथ क्लापयामासथुः क्लापयामास क्लापयामास क्लापयामासिव क्लापयामासिम। आत्मनेपदपक्षे क्लापयाञ्चक्रे क्लापयाञ्चक्राते क्लापयाञ्चक्रिरे क्लापयाञ्चकृषे क्लापयाञ्चक्राथे क्लापयाञ्चकृड्ढे
क्लापयान् चक्रे क्लापयान् चक्रुवहे क्लापयान् चक्रिमहे। ततः लुटि परस्मैपदपक्षे क्लापयिता क्लापयितारौ क्लापयितारः क्लापयितासि क्लापयितास्थः क्लापयितास्थः क्लापयितास्मि क्लापयितास्वः क्लापयितास्मः। आत्मनेपदपक्षे क्लापयिता क्लापयितारौ क्लापयितारः क्लापयितासे क्लापयितासाथे क्लापयिताध्वे क्लापयिताहे क्लापयितास्वहे क्लापयितास्महे। दृटि परस्मैपदपक्षे क्लापयिष्यति क्लापयिष्यतः क्लापयिष्यन्ति क्लापयिष्यसि क्लापयिष्यथः क्लापयिष्यथ क्लापयिष्यामि क्लापयिष्यावः क्लापयिष्यामः। आत्मनेपदपक्षे क्लापयिष्यते क्लापयिष्येते क्लापयिष्यन्ते क्लापयिष्यसे क्लापयिष्येथे क्लापयिष्यध्वे क्लापयिष्ये क्लापयिष्यावहे क्लापयिष्यामहे। ततः लोटि परस्मैपदपक्षे क्लापयतु क्लापयतात् क्लापयतां क्लापयन्तु क्लापय क्लापयतात् क्लापयतं क्लापयत क्लापयानि क्लापयाव क्लापयाम। आत्मनेपदपक्षे क्लापयतां क्लापयेतां क्लापयन्तां क्लापयस्व क्लापयेथां क्लापयध्वं क्लापयै क्लापयावहै क्लापयामहै। ततः लङि परस्मैपदपक्षे अक्लापयत् अक्लापयताम् अक्लापयन् अक्लापयथाः अक्लापयेथाम् अक्लापयध्वम् अक्लापये नैव लङि परस्मैपदे खलु अक्लापयत् अक्लापयताम् अक्लापयन् अक्लापयः अक्लापयतम् अक्लापयत अक्लापयन् अक्लापयाव अक्लापयाम। आत्मनेपदपक्षे अक्लापयत अक्लापयेताम् अक्लापयन्त अक्लापयथाः अक्लापयेथाम् अक्लापयध्वम् अक्लापये अक्लापयावहि अक्लापयामहि। ततः विधिलिङि परस्मैपदपक्षे क्लापयेत् क्लापयेत् क्लापयेतां क्लापयेयुः क्लापयेः क्लापयेत्तं क्लापयेत क्लापयेयं क्लापयेव क्लापयेम। आत्मनेपदपक्षे क्लापयेत क्लापयेयातां क्लापयेरन् क्लापयेथाः क्लापयेयाथां क्लापयेध्वं क्लापयेय क्लापयेवहि क्लापयेमहि। ततः लुङि आशीलिङि परस्मैपदपक्षे क्लाप्यात् क्लाप्यास्तां क्लाप्यासुः क्लाप्याः क्लाप्यास्तं क्लाप्यास्ता क्लाप्यासं क्लाप्यास्व क्लाप्यास्म। आत्मनेपदपक्षे क्लापयिषीष्ठ क्लापयिषीयास्तां क्लापयिषीरन् क्लापयिषीष्ठाः क्लापयिषीयास्थां क्लापयिषीढ्वं क्लापयिषीय क्लापयिषीवहि क्लापयिषीमहि। ततः लुङि परस्मैपदपक्षे अचिक्लपत् अचिक्लपताम् अचिक्लपन् अचिक्लपः अचिक्लपतम् अचिक्लपता अचिक्लपम् अचिक्लपाव अचिक्लपाम। आत्मनेपदपक्षे अचिक्लपत अचिक्लपेताम् अचिक्लपन्त अचिक्लपथाः अचिक्लपेथाम् अचिक्लपध्वम् अचिक्लपे अचिक्लपावहि अचिक्लपामहि। ततः लृङि परस्मैपदपक्षे अक्लापयिष्यत् अक्लापयिष्यताम् अक्लापयिष्यन् अक्लापयिष्यः अक्लापयिष्यतम् अक्लापयिष्यत अक्लापयिष्यम् अक्लापयिष्याव अक्लापयिष्याम। आत्मनेपदपक्षे अक्लापयिष्यत अक्लापयिष्येताम् अक्लापयिष्यन्त अक्लापयिष्यथाः अक्लापयिष्येथाम् अक्लापयिष्यध्वम् अक्लापयिष्ये अक्लापयिष्यावहि अक्लापयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। ततः अग्रे धातुः दृश्यते चुटिच्छेदने छेदनार्थकः एषः धातुः भवति। इदित्वात्मम् अणिचि सति चुण्टि इति धातुः भवति। अतः तस्य लटि परस्मैपदपक्षे चुण्टयति चुण्टयतः चुण्टयन्ति चुण्टयसि चुण्टयथः चुण्टयथ चुण्टयामि चुण्टयावः चुण्टयामः। तदनन्तरम् आम् अग्रे आत्मनेपदपक्षे चुण्टयते चुण्टयेते चुण्टयन्ते चुण्टयसे चुण्टयेथे चुण्टयध्वे चुण्टये चुण्टयावहे चुण्टयामहे। लिटि परस्मैपदपक्षे चुण्टयान् चकार चुण्टयान् चक्रतुः चुण्टयान् चक्रुः चुण्टयान् चकर्थ चुण्टयान् चक्रथुः चुण्टयान् चक्र चुण्टयान् चकार चुण्टयान् चकर चुण्टयान् चक्रुव चुण्टयान् चक्रमा। भुवः अनुप्रयोगे चुण्टयां बभूव चुण्टयां बभूवतुः चुण्टयां बभूवुः चुण्टयां बभूविथ चुण्टयां बभूवथुः चुण्टयां बभूव चुण्टयां बभूव चुण्टयां बभूविव चुण्टयां बभूविम। असः अनुप्रयोगे चुण्टयामास चुण्टयामासतुः चुण्टयामासुः चुण्टयामासिथ चुण्टयामासथुः चुण्टयामास चुण्टयामास चुण्टयामासिव चुण्टयामासिम।
आत्मनेपदपक्षे चुण्टयां चक्रे चुण्टयां चक्राते चुण्टयां चक्रिरे चुण्टयां चकृषे चुण्टयां चक्राथे चुण्टयां चकृड्वे चुण्टयां चक्रे चुण्टयां चकृवहे चुण्टयां चकृमहे। लुटि परस्मैपदपक्षे चुण्टयिता चुण्टयितारौ चुण्टयितारः चुण्टयितासि चुण्टयितास्थः चुण्टयितास्था चुण्टयितास्मि चुण्टयितास्वः चुण्टयितास्मः। आत्मनेपदपक्षे चुण्टयिता चुण्टयितारौ चुण्टयितारः चुण्टयितासे चुण्टयितासाथे चुण्टयिताध्वे चुण्टयिताहे चुण्टयितास्वहे चुण्टयितास्महे। लृटि परस्मैपदपक्षे चुण्टयिष्यति चुण्टयिष्यतः चुण्टयिष्यन्ति चुण्टयिष्यसि चुण्टयिष्यथः चुण्टयिष्यथः चुण्टयिष्यामि चुण्टयिष्यावः चुण्टयिष्यामः। आत्मनेपदपक्षे चुण्टयिष्यते चुण्टयिष्येते चुण्टयिष्यन्ते चुण्टयिष्यसे चुण्टयिष्येथे चुण्टयिष्यध्वे चुण्टयिष्ये चुण्टयिष्यावहे चुण्टयिष्यामहे। ततः लोटि परस्मैपदपक्षे चुण्टयतु चुण्टयतात् चुण्टयतां चुण्टयन्तु चुण्टय चुण्टयतात् चुण्टयतं चुण्टयत चुण्टयानि चुण्टयाव चुण्टयाम। आत्मनेपदपक्षे चुण्टयतां चुण्टयेतां चुण्टयन्तां चुण्टयस्व चुण्टयेथां चुण्टयध्वं चुण्टयै चुण्टयावहै चुण्टयामहै। ततः लङि परस्मैपदपक्षे अचुण्टयत् अचुण्टयताम् अचुण्टयन् अचुण्टयः अचुण्टयतम् अचुण्टयत अचुण्टयम् अचुण्टयाव अचुण्टयाम। आत्मनेपदपक्षे अचुण्टयता अचुण्टयेताम् अचुण्टयन्ता अचुण्टयथाः अचुण्टयेथाम् अचुण्टयध्वम् अचुण्टये अचुण्टयावहि अचुण्टयामहि। ततः विधिलिङि परस्मैपदपक्षे चुण्टयेत् चुण्टयेतां चुण्टयेयुः चुण्टयेथाः नैव चुण्टयेता नैव मध्यमपुरुषे एकवचने चुण्टयेः चुण्टयेतं चुण्टयेत चुण्टयेयं चुण्टयेव चुण्टयेम। आत्मनेपदपक्षे चुण्टयेत चुण्टयेयातां चुण्टयेरन् चुण्टयेथाः चुण्टयेयाथां चुण्टयेध्वं चुण्टयेय चुण्टयेवहि चुण्टयेमहि। आशीलिङि परस्मैपदपक्षे चुण्ट्यात् चुण्ट्यास्तां चुण्ट्यासुः चुण्ट्याः चुण्ट्यास्तं चुण्ट्यास्ता चुण्ट्यासं चुण्ट्यास्व चुण्ट्यास्म। आत्मनेपदपक्षे चुण्टयीषीष्ट चुण्टयीषीयास्तां चुण्टयीषीरन् चुण्टयीषीष्ठाः चुण्टयीषीयास्थां चुण्टयीषीढ्वं चुण्टयीषीय चुण्टयीषीवहि चुण्टयीषीमहि। ततः लुङि परस्मैपदपक्षे अचुचुण्टत् अचुचुण्टताम् अचुचुण्टन् अचुचुण्टः अचुचुण्टतम् अचुचुण्टत अचुचुण्टम् अचुचुण्टाव अचुचुण्टाम। आत्मनेपदपक्षे अचुचुण्टत अचुचुण्टेताम् अचुचुण्टन्त अचुचुण्टथाः अचुचुण्टेथाम् अचुचुण्टध्वम् अचुचुण्टे अचुचुण्टावहि अचुचुण्टामहि। ततः लृङि परस्मैपदपक्षे अचुण्टयिष्यत् अचुण्टयिष्यताम् अचुण्टयिष्यन् अचुण्टयिष्यः अचुण्टयिष्यतम् अचुण्टयिष्यत अचुण्टयिष्यम् अचुण्टयिष्याव अचुण्टयिष्याम। आत्मनेपदपक्षे अचुण्टयिष्यत अचुण्टयिष्येताम् अचुण्टयिष्यन्त अचुण्टयिष्यथाः अचुण्टयिष्येथाम् अचुण्टयिष्यध्वम् अचुण्टयिष्ये अचुण्टयिष्यावहि अचुण्टयिष्यामहि। निजभावपक्षे लटि चुण्टति चुण्टतः चुण्टन्ति चुण्टसि चुण्टथः चुण्टथः चुण्टामि चुण्टावः चुण्टामः। ततः अग्रे लिटि चुचुण्ट चुचुण्टतुः चुचुण्टुः चुचुण्टिथ चुचुण्टथुः चुचुण्ट चुचुण्ट चुचुण्टिव चुचुण्टिम। लुटि चुण्टिता चुण्टितारौ चुण्टितारः चुण्टितासि चुण्टितास्थः चुण्टितास्थः चुण्टितास्मि चुण्टितास्वः चुण्टितास्मः। लृटि चुण्टिष्यति चुण्टिष्यतः नैव चुण्टिष्यति चुण्टिष्यतः चुण्टिष्यन्ति चुण्टिष्यसि चुण्टिष्यथः चुण्टिष्यथः चुण्टिष्यामि चुण्टिष्यावः चुण्टिष्यामः। लोटि चुण्टतु चुण्टतात् चुण्टतां चुण्टन्तु चुण्टचुण्टतात् चुण्टतं चुण्टत चुण्टानि चुण्टाव चुण्टाम। लङि अचुण्टत् अचुण्टताम् अचुण्टन् अचुण्टः अचुण्टतम् अचुण्टत अचुण्टम् अचुण्टाव अचुण्टाम। विधिलिङि चुण्टेत् चुण्टेतां चुण्टेयुः चुण्टेः चुण्टेतं चुण्टेत चुण्टेयं चुण्टेव चुण्टेम। आशीलिङि चुण्ट्यात् चुण्ट्यास्तां चुण्ट्यासुः चुण्ट्याः चुण्ट्यास्तं चुण्ट्यास्ता चुण्ट्यासं चुण्ट्यास्व चुण्ट्यास्म। लुङि अचुण्टीत् अचुण्टिष्टाम् अचुण्टिषुः अचुण्टीः अचुण्टिष्टम् अचुण्टिष्ट अचुण्टिषम् अचुण्टिष्व अचुण्टिष्म। लृङि अचुण्टिष्यत् अचुण्टिष्यताम् अचुण्टिष्यन् अचुण्टिष्यः अचुण्टिष्यतम् अचुण्टिष्यत अचुण्टिष्यम् अचुण्टिष्याव अचुण्टिष्याम इति इमानि रूपाणि अस्य धातोः भवन्ति। अग्रे धातुः दृश्यते इलप्रेरणे तत्र लटः एलयति लुङः च ऐलिलत् इति रूपद्वयं प्रदत्तं दृश्यते। अस्तु अस्य सर्वाणि रूपाणि वदामः। लटि परस्मैपदपक्षे नाम तदेव णिचि परतः लघुपदगुणः भवति खलु अतः इकारः एकाररूपेण श्रूयते एलि इति धातुः जायते। अस्य लटि परस्मैपदपक्षे
एलयति एलयतः एलयन्ति एलयसि एलयथः एलयथ एलयामि एलयावः एलयामः। आत्मनेपदपक्षे एलयते एलयेते एलयन्ते एलयसे एलयेथे एलयध्वे एलये एलयावहे एलयामहे। ततः अग्रे लिटि परस्मैपदपक्षे एलयाञ्चकार एलयाञ्चक्रतुः एलयाञ्चक्रुः एलयाञ्चकर्थ एलयाञ्चक्रतुः एलयाञ्चक्र एलयाञ्चकार एलयाञ्चकर एलयाञ्चकृव एलयाञ्चकृम। भुवः अनुप्रयोगे एलयां बभूव एलयां बभूवतुः एलयां बभूवुः एलयां बभूविथ एलयां बभूवथुः एलयां बभूव एलयां बभूव एलयां बभूविव एलयां बभूविम। असः अनुप्रयोगे एलयामास एलयामासतुः एलयामासुः एलयामासिथ एलयामासतुः एलयामास एलयामास एलयामासिव एलयामासिम। ततः तत्र आत्मनेपदपक्षे एलयाञ्चक्रे एलयाञ्चक्राते एलयाञ्चक्रिरे एलयाञ्चकृषे एलयाञ्चक्राथे एलयाञ्चकृढ्वे एलयाञ्चक्रे एलयाञ्चकृवहे एलयाञ्चकृमहे। लुटि परस्मैपदपक्षे एलयिता एलयितारौ एलयितारः एलयितासि एलयितास्थः एलयितास्थ एलयितास्मि एलयितास्वः एलयितास्मः। आत्मनेपदपक्षे एलयिता एलयितारौ एलयितारः एलयितासे एलयितासाथे एलयिताध्वे एलयिताहे एलयितास्वहे एलयितास्महे। लृटि परस्मैपदपक्षे एलयिष्यति एलयिष्यतः एलयिष्यन्ति एलयिष्यसि एलयिष्यथः एलयिष्यथ एलयिष्यामि एलयिष्यावः एलयिष्यामः। आत्मनेपदपक्षे एलयिष्यते एलयिष्येते एलयिष्यन्ते एलयिष्यसे एलयिष्येथे एलयिष्यध्वे एलयिष्ये एलयिष्यावहे एलयिष्यामहे। अग्रे लङ्लकारः भवति। अत्र आडजादीनाम् आटश्च इति आट् वृद्धिश्च स्मर्तव्या। तत्र परस्मैपदपक्षे ऐलयत् ऐलयताम् ऐलयन् ऐलयः ऐलयतम् ऐलयत ऐलयम् ऐलयाव ऐलयाम। आत्मनेपदपक्षे ऐलयत ऐलयेताम् ऐलयन्त ऐलयथाः ऐलयेथाम् ऐलयध्वम् ऐलये ऐलयावहि ऐलयामहि। विधिलिङ्गि परस्मैपदपक्षे एलयेत एलयेताम् एलयेयुः एलयेः एलयेतम् एलयेत एलयेयम् एलयेव एलयेम। आत्मनेपदपक्षे एलयेत एलयेयाताम् एलयेरन् एलयेथाः एलयेयाथाम् एलयेध्वम् एलयेय एलयेवहि एलयेमहि। आशीलिङ्गि परस्मैपदपक्षे एल्यात् एल्यास्ताम् एल्यासुः एल्याः एल्यास्तम् एल्यास्त एल्यासम् एल्यास्व एल्यास्म। आत्मनेपदपक्षे एलयिषीष्ट एलयिषीयास्ताम् एलयिषीरन् एलयिषीष्ठाः एलयिषीयास्थाम् एलयिषीढ्वम् एलयिषीय एलयिषीवहि एलयिषीमहि इति इमानि रूपाणि लृट्लकारे अत्र भवन्ति। ततः नैव आशीलिङ्लकारे इमानि भवन्ति। इदानीं लुङ्लकारं वयं पश्यामश्चेत् तत्र मूले अपि आडागमादिकं विधाय रूपं प्रदत्तं वर्तते ऐलिलत् इति। अतः परस्मैपदपक्षे अत्र वयम् ऐलिलत् ऐललत् ऐललत् ऐलिलत् ऐलिलताम् ऐलिलन् ऐलिलः ऐलिलतम् ऐलिलत ऐलिलम् ऐलिलाव ऐलिलाम। आत्मनेपदपक्षे ऐलिलत ऐलिलत ऐलिलेताम् ऐलिलन्त ऐलिलथाः ऐलिलेथाम् ऐलिलध्वम् ऐलिले ऐलिलावहि ऐलिलामहि इति इमानि रूपाणि लुङि। लृङि परस्मैपदपक्षे तदेव आटश्च आडजादीनाम् आटश्च इति स्मर्तव्यं। परस्मैपदपक्षे ऐलयिष्यत् ऐलयिष्यताम् ऐलयिष्यन् ऐलयिष्यः ऐलयिष्यतम् ऐलयिष्यत ऐलयिष्यम् ऐलयिष्याव ऐलयिष्याम। आत्मनेपदपक्षे ऐलयिष्यत ऐलयिष्येताम् ऐलयिष्यन्त ऐलयिष्यथाः ऐलयिष्येथाम् ऐलयिष्यध्वम् ऐलयिष्ये ऐलयिष्यावहि ऐलयिष्यामहि इति इमानि रूपाणि भवन्ति। अग्रे धातुः दृश्यते म्रक्षम्लेच्छने इति। तस्य लटि परस्मैपदपक्षे म्रक्षयति म्रक्षयतः म्रक्षयन्ति म्रक्षयसि म्रक्षयथः म्रक्षयथ म्रक्षयामि म्रक्षयावः म्रक्षयामः। आत्मनेपदपक्षे म्रक्षयते म्रक्षयेते म्रक्षयन्ते म्रक्षयसे म्रक्षयेथे म्रक्षयध्वे म्रक्षये म्रक्षयावहे म्रक्षयामहे। यतोहि म्रक्षि इति धातुः भवति खलु ण्यन्तः। अतः
लिटि परस्मैपदपक्षे मृक्षयाञ्चकार मृक्षयाञ्चक्रतुः मृक्षयाञ्चक्रुः मृक्षयाञ्चकर्थ मृक्षयाञ्चक्रतुः मृक्षयान् चक्र मृक्षयाञ्चकार मृक्षयाञ्चक्र मृक्षयाञ्चक्रुव मृक्षयाञ्चक्रुम भुवः अनुप्रयोगे मृक्षयां बभूव मृक्षयां बभूवतुः मृक्षयां बभूवुः मृक्षयां बभूविथ मृक्षयां बभूवथुः मृक्षयां बभूव मृक्षयां बभूव मृक्षयां बभूविव मृक्षयां बभूविम असः अनुप्रयोगे मृक्षयामास मृक्षयामासतुः मृक्षयामासुः मृक्षयामासिथ मृक्षयामासथुः मृक्षयामास मृक्षयामास मृक्षयामासिव मृक्षयामासिम आत्मनेपदपक्षे मृक्षयाञ्चक्रे मृक्षयाञ्चक्राते मृक्षयाञ्चक्रिरे मृक्षयाञ्चक्राथे मृक्षयाञ्चकृषे मृक्षयाञ्चक्राथे मृक्षयाञ्चकृड्भे मृक्षयाञ्चक्रे मृक्षयाञ्चकृवहे मृक्षयाञ्चकृमहे तदनन्तरम् अग्रे रूपं भवति लुटि परस्मैपदपक्षे रूपाणि एवं भवन्ति मृक्षयिता मृक्षयितारो मृक्षयितारः मृक्षयितासि मृक्षयितास्थः मृक्षयितास्थ मृक्षयितास्मि मृक्षयितास्वः मृक्षयितास्मः ततः आत्मनेपदपक्षे मृक्षयिता मृक्षयितारो मृक्षयितारः मृक्षयितासे मृक्षयितासाथे मृक्षयिताध्वे मृक्षयिताहे मृक्षयितास्वहे मृक्षयितास्महे दृटि परस्मैपदपक्षे मृक्षयिष्यति मृक्षयिष्यतः मृक्षयिष्यन्ति मृक्षयिष्यसि मृक्षयिष्यथः मृक्षयिष्यथ मृक्षयिष्यामि मृक्षयिष्यावः मृक्षयिष्यामः आत्मनेपदपक्षे मृक्षयिष्यते मृक्षयिष्येते मृक्षयिष्यन्ते मृक्षयिष्यसे मृक्षयिष्येथे मृक्षयिष्यध्वे मृक्षयिष्ये मृक्षयिष्यावहे मृक्षयिष्यामहे लोटि परस्मैपदपक्षे मृक्षयतु मृक्षयतात् मृक्षयतां मृक्षयन्तु मृक्षय मृक्षयतात् मृक्षयतं मृक्षयत मृक्षयाणि मृक्षयाव मृक्षयाम आत्मनेपदपक्षे मृक्षयतां मृक्षयेतां मृक्षयन्तां मृक्षयस्व मृक्षयेथां मृक्षयध्वं मृक्षयै मृक्षयावहै मृक्षयामहै ततः लङि परस्मैपदपक्षे अमृक्षयत् अमृक्षयताम् अमृक्षयन् अमृक्षयः अमृक्षयतम् अमृक्षयत अमृक्षयम् अमृक्षयाव अमृक्षयाम आत्मनेपदपक्षे अमृक्षयत अमृक्षयेताम् अमृक्षयन्त अमृक्षयथाः अमृक्षयेथाम् अमृक्षयध्वम् अमृक्षये अमृक्षयावहि अमृक्षयामहि ततः विधिलिङि परस्मैपदपक्षे मृक्षयेत् मृक्षयेतां मृक्षयेयुः मृक्षयेः मृक्षयेतां मृक्षये मृक्षयेतं मृक्षयेत मृक्षयेयं मृक्षयेव मृक्षयेम आत्मनेपदपक्षे मृक्षयेत मृक्षयेयातां मृक्षयेरन् मृक्षयेथाः मृक्षयेयाथां मृक्षयेध्वं मृक्षयेय मृक्षयेवहि मृक्षयेमहि ततः आशीलिङि परस्मैपदपक्षे मृक्षयात् मृक्षयास्तां मृक्षयासुः मृक्षयाः मृक्षयास्तं मृक्षयास्त मृक्षयासं मृक्षयास्व मृक्षयास्म आत्मनेपदपक्षे मृक्षयिषीष्ट मृक्षयिषीयास्तां मृक्षयिषि मृक्षयिषीष्ठाः मृक्षयिषीयास्थां मृक्षयिषीढ्वं मृक्षयिषीय मृक्षयिषीवहि मृक्षयिषीमहि ततः लुङि परस्मैपदपक्षे अमं मृक्षत् अमं मृक्षताम् अमं मृक्षन् अमं मृक्षः अमं मृक्षतम् अमं मृक्षत अमं मृक्षम् अमं मृक्षाव अमं मृक्षाम आत्मनेपदपक्षे अमं मृक्षत अमं मृक्षेताम् अमं मृक्षन्त अमं मृक्षथाः अमं मृक्षेथाम् अमं मृक्षध्वम् अमं मृक्षे अमं मृक्षावहि अमं मृक्षामहि ततः लृङि परस्मैपदपक्षे अम्रक्षयिष्यत् अम्रक्षयिष्यताम् अम्रक्षयिष्यन् अम्रक्षयिष्यः अम्रक्षयिष्यतम् अम्रक्षयिष्यत अम्रक्षयिष्यम् अम्रक्षयिष्याव अम्रक्षयिष्याम आत्मनेपदपक्षे अम्रक्षयिष्यत अम्रक्षयिष्येताम् अम्रक्षयिष्यन्त अम्रक्षयिष्यथाः अम्रक्षयिष्येथाम् अम्रक्षयिष्यध्वम् अम्रक्षयिष्ये अम्रक्षयिष्यावहि अम्रक्षयिष्यामहि इति इमानि रूपाणि अत्र भवन्ति अग्रे धातुः वर्तते म्लेच्छ अव्यक्तायां वाचि इति अस्य रूपाणि अधुना वदामः
ण्यन्तः अत्र धातुः भवति म्लेच्छि इति। अतः तस्य लटिपरस्मैपदपक्षे म्लेच्छयति म्लेच्छयतः म्लेच्छयन्ति म्लेच्छयसि म्लेच्छयर्थः म्लेच्छयथः म्लेच्छयामि म्लेच्छयावः म्लेच्छयामः। आत्मनेपदपक्षे म्लेच्छयते म्लेच्छयेते म्लेच्छयन्ते म्लेच्छयसे म्लेच्छयेथे म्लेच्छयध्वे म्लेच्छये म्लेच्छयावहे म्लेच्छयामहे। लिटिपरस्मैपदपक्षे म्लेच्छयाञ्चकार म्लेच्छयाञ्चक्रतुः म्लेच्छयाञ्चक्रुः म्लेच्छयाञ्चकार म्लेच्छयाञ्चकर्थ म्लेच्छयाञ्चक्रतुः म्लेच्छयाञ्चक्र। उत्तमपुरुषे म्लेच्छयाञ्चकार म्लेच्छयाञ्चकर म्लेच्छयाञ्चकृव म्लेच्छयाञ्चकृम। भुवः अनुप्रयोगे म्लेच्छयां बभूव म्लेच्छयां बभूवतुः म्लेच्छयां बभूवुः म्लेच्छयां बभूविथ म्लेच्छयां बभूवथुः म्लेच्छयां बभूव म्लेच्छयां बभूव म्लेच्छयां बभूविव म्लेच्छयां बभूविम। असः अनुप्रयोगे म्लेच्छयामास म्लेच्छयामासतुः म्लेच्छयामासुः म्लेच्छयामासिथ म्लेच्छयामासथुः म्लेच्छयामास म्लेच्छयामास म्लेच्छयामासिव म्लेच्छयामासिम। ततः आत्मनेपदपक्षे म्लेच्छयाञ्चक्रे म्लेच्छयाञ्चक्राते म्लेच्छयाञ्चक्रिरे म्लेच्छयाञ्चकृषे म्लेच्छयाञ्चक्राथे म्लेच्छयाञ्चकृढ्वे म्लेच्छयाञ्चक्रे म्लेच्छयाञ्चकृवहे म्लेच्छयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे म्लेच्छयिता म्लेच्छयितारो म्लेच्छयितारः म्लेच्छयितासि म्लेच्छयितास्थः म्लेच्छयितास्था म्लेच्छयितास्मि म्लेच्छयितास्वः म्लेच्छयितास्मः। आत्मनेपदपक्षे म्लेच्छयिता म्लेच्छयितारो म्लेच्छयितारः म्लेच्छयितासे म्लेच्छयितासाथे म्लेच्छयिताध्वे म्लेच्छयिताहे म्लेच्छयितास्वहे म्लेच्छयितास्महे। ततः लृटिपरस्मैपदपक्षे म्लेच्छयिष्यति म्लेच्छयिष्यतः म्लेच्छयिष्यन्ति म्लेच्छयिष्यसि म्लेच्छयिष्यर्थः म्लेच्छयिष्यथः म्लेच्छयिष्यामि म्लेच्छयिष्यावः म्लेच्छयिष्यामः। लृटि वदामः म्लेच्छयिष्यति म्लेच्छयिष्यतः म्लेच्छयिष्यन्ति म्लेच्छयिष्यसि म्लेच्छयिष्यथः म्लेच्छयिष्यथः म्लेच्छयिष्यामि म्लेच्छयिष्यावः म्लेच्छयिष्यामः। आत्मनेपदपक्षे म्लेच्छयिष्यते म्लेच्छयिष्येते म्लेच्छयिष्यन्ते म्लेच्छयिष्यसे म्लेच्छयिष्येथे म्लेच्छयिष्यध्वे म्लेच्छयिष्ये म्लेच्छयिष्यावहे म्लेच्छयिष्यामहे। ततः लोटिपरस्मैपदपक्षे म्लेच्छयतु म्लेच्छयतात् म्लेच्छयतां म्लेच्छयन्तु म्लेच्छय म्लेच्छयतात् म्लेच्छयतं म्लेच्छयता म्लेच्छयानि म्लेच्छयाव म्लेच्छयाम। आत्मनेपदपक्षे म्लेच्छयतां म्लेच्छयेतां म्लेच्छयन्तां म्लेच्छयस्व म्लेच्छयेथां म्लेच्छयध्वं म्लेच्छयै म्लेच्छयावहै म्लेच्छयामहै। ततः लङिपरस्मैपदपक्षे अम्लेच्छयत् अम्लेच्छयताम् अम्लेच्छयन् अम्लेच्छयः अम्लेच्छयतम् अम्लेच्छयत अम्लेच्छयम् अम्लेच्छयाव अम्लेच्छयाम। आत्मनेपदपक्षे अम्लेच्छयत अम्लेच्छयताम् अम्लेच्छयन्ता अम्लेच्छयः अम्लेच्छयत्थां नैव अम्लेच्छयत अम्लेच्छयेताम् अम्लेच्छयन्त अम्लेच्छयत्थाः अम्लेच्छयेथाम् अम्लेच्छयेध्वम् अम्लेच्छये अम्लेच्छयावहि अम्लेच्छयामहि। ततः विधिलिङ्गिपरस्मैपदपक्षे म्लेच्छयेत् म्लेच्छयेतां म्लेच्छयेयुः म्लेच्छयेः म्लेच्छयेतं म्लेच्छयेत म्लेच्छयेयं म्लेच्छयेव म्लेच्छयेम। आत्मनेपदपक्षे म्लेच्छयेत म्लेच्छयेयाथां म्लेच्छयेरन् म्लेच्छयेथाः म्लेच्छयेयाथां म्लेच्छयेध्वं म्लेच्छयेय म्लेच्छयेवहि म्लेच्छयेमहि। ततः आशीलिङ्गपरस्मैपदपक्षे म्लेच्छ्यात् म्लेच्छ्यास्तां म्लेच्छ्यासुः म्लेच्छ्याः म्लेच्छ्यास्तं म्लेच्छ्यास्ता म्लेच्छ्यासं म्लेच्छ्यास्व म्लेच्छ्यास्म। आत्मनेपदपक्षे म्लेच्छयिषीष्ट म्लेच्छयिषीयास्तां म्लेच्छयिषीरन् म्लेच्छयिषीष्ठाः म्लेच्छयिषीयास्थां म्लेच्छयिषीढ्वं म्लेच्छयिषीय म्लेच्छयिषीवहि म्लेच्छयिषीमहि। ततः विधिलिङ्गिपरस्मैपदपक्षे अमिम्लेच्छत् अमिम्लेच्छताम् अमिम्लेच्छन् अमिम्लेच्छः अमिम्लेच्छतम् अमिम्लेच्छत। क्षन्तव्यः लुङ्लकारः एषः तस्य परस्मैपदपक्षे अमिम्लेच्छत् अमिम्लेच्छताम् अमिम्लेच्छन् अमिम्लेच्छः अमिम्लेच्छतम् अमिम्लेच्छत अमिम्लेच्छम् अमिम्लेच्छाव अमिम्लेच्छाम। ततः आशीलिङ्गिपरस्मैपदपक्षे नैव आत्मनेपदपक्षे लुङि अमिम्लेच्छत अमिम्लेच्छेताम् अमिम्लेच्छन्त अमिम्लेच्छथाः अमिम्लेच्छेथाम् अमिम्लेच्छध्वम् अमिम्लेच्छे अमिम्लेच्छावहि अमिम्लेच्छामहि इति
इमानि रूपाणि अत्र भवन्ति। लृङि परस्मैपदपक्षे अम्लेच्छयिष्यत् अम्लेच्छयिष्यताम् अम्लेच्छयिष्यन् अम्लेच्छयिष्यः अम्लेच्छयिष्यतम् अम्लेच्छयिष्यत अम्लेच्छयिष्यम् अम्लेच्छयिष्याव अम्लेच्छयिष्याम अम्लेच्छयिष्यामः वस्तुतः एवम् उच्चारणं कर्तव्यम् अम्लेच्छयिष्यत् अम्लेच्छयिष्यताम् इत्यादि। अस्तु इति म्लेच्छ इति धातोः रूपाणि भवन्ति। अग्रे धातवः सन्ति। धातुः वर्तते ब्रूस, तदनन्तरं बर्ह, हिंसार्थकम् इदं धातुद्वयं भवति। अत्र ब्रूस इति धातोः निचि सति तत्र ब्रूसि इति धातुः जायते। तस्य लटिपरस्मैपदपक्षे ब्रूसयति ब्रूसयतः ब्रूसयन्ति ब्रूसयसि ब्रूसयथः ब्रूसयथ ब्रूसयामि ब्रूसयावः ब्रूसयामः आत्मनेपदपक्षे ब्रूसयते ब्रूसयेते ब्रूसयन्ते ब्रूसयसे ब्रूसयथे ब्रूसयध्वे ब्रूसये ब्रूसयावहे ब्रूसयामहे। तदनन्तरं अग्रे लिट् लकारः भवति। तस्य परस्मैपदपक्षे ब्रूसयाञ्चकार ब्रूसयाञ्चक्रतुः ब्रूसयाञ्चक्रुः ब्रूसयान् चकर्थ ब्रूसयाञ्चक्रतुः ब्रूसयाञ्चक्र ब्रूसयाञ्चकार ब्रूसयान् चकर ब्रूसयाञ्चक्रुव ब्रूसयाञ्चक्रुम। भुवः अनुप्रयोगे ब्रूसयां बभूव ब्रूसयां बभूवतुः ब्रूसयां बभूवुः ब्रूसयां बभूविथ ब्रूसयां बभूवथुः ब्रूसयां बभूव ब्रूसयां बभूव ब्रूसयां बभूविव ब्रूसयां बभूविम। असः अनुप्रयोगे ब्रूसयामास ब्रूसयामासतुः ब्रूसयामासुः ब्रूसयामासिथ ब्रूसयामासतुः ब्रूसयामास ब्रूसयामास ब्रूसयामासिव ब्रूसयामासिम। ततः लुटि परस्मैपदपक्षे नैव लिटि आत्मनेपदपक्षे ब्रूसयाञ्चक्रे ब्रूसयाञ्चक्राते ब्रूसयाञ्चक्रिरे ब्रूसयाञ्चकृषे ब्रूसयाञ्चक्राते ब्रूसयाञ्चकृड्भे ब्रूसयाञ्चक्रे ब्रूसयाञ्चकृवहे ब्रूसयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे ब्रूसयिता ब्रूसयितारो ब्रूसयितारः ब्रूसयितासि ब्रूसयितास्थः ब्रूसयितास्थ ब्रूसयितास्मि ब्रूसयितास्वः ब्रूसयितास्मः आत्मनेपदपक्षे ब्रूसयिता ब्रूसयितारो ब्रूसयितारः ब्रूसयितासे ब्रूसयितासाथे ब्रूसयिताध्वे ब्रूसयिताहे ब्रूसयितास्वहे ब्रूसयितास्महे। ततः लृटि परस्मैपदपक्षे ब्रूसयिष्यति ब्रूसयिष्यतः ब्रूसयिष्यन्ति ब्रूसयिष्यसि ब्रूसयिष्यथः ब्रूसयिष्यथ ब्रूसयिष्यामि ब्रूसयिष्यावः ब्रूसयिष्यामः आत्मनेपदपक्षे ब्रूसयिष्यते ब्रूसयिष्येते ब्रूसयिष्यन्ते ब्रूसयिष्यसे ब्रूसयिष्येथे ब्रूसयिष्यध्वे ब्रूसयिष्ये ब्रूसयिष्यावहे ब्रूसयिष्यामहे। ततः लोटि परस्मैपदपक्षे ब्रूसयतु ब्रूसयतात् ब्रूसयतं ब्रूसयतां ब्रूसयन्तु ब्रूसय ब्रूसयतात् ब्रूसयतं ब्रूसयता ब्रूसयानि ब्रूसयाव ब्रूसयाम आत्मनेपदपक्षे ब्रूसयतां ब्रूसयेतां ब्रूसयन्तां ब्रूसयस्व ब्रूसयेथां ब्रूसयध्वं ब्रूसयै ब्रूसयावहै ब्रूसयामहै। ततः लङि परस्मैपदपक्षे अब्रूसयत् अब्रूसयताम् अब्रूसयन् अब्रूसयः अब्रूसयतम् अब्रूसयता अब्रूसयम् अब्रूसयाव अब्रूसयाम आत्मनेपदपक्षे अब्रूसयत अब्रूसयेताम् अब्रूसयन्ता अब्रूसयथाः अब्रूसयेथाम् अब्रूसयध्वम् अब्रूसये अब्रूसयावहि अब्रूसयामहि। ततः विधिलिङि परस्मैपदपक्षे ब्रूसयेत् ब्रूसयेतां ब्रूसयेयुः ब्रूसयेः ब्रूसयेतं ब्रूसयेता ब्रूसयेयं ब्रूसयेव ब्रूसयेम आत्मनेपदपक्षे ब्रूसयेत ब्रूसयेयातां ब्रूसयेयुः नैव ब्रूसयेत ब्रूसयेयातां ब्रूसयेरन् ब्रूसयेथाः ब्रूसयेयाथां ब्रूसयेध्वं ब्रूसयेय ब्रूसयेवहि ब्रूसयेमहि। ततः आशीलिङि परस्मैपदपक्षे ब्रूस्यात् ब्रूस्यास्तां ब्रूस्यासुः ब्रूस्याः ब्रूस्यास्तं ब्रूस्यास्ता ब्रूस्यासं ब्रूस्यास्व ब्रूस्यास्म आत्मनेपदपक्षे ब्रूसैषीष्ट ब्रूसैषीयास्तां ब्रूसैषीरन् ब्रूसैषीष्ठाः ब्रूसैषीयास्थां ब्रूसैषीढ्वं ब्रूसैषीय ब्रूसैषीवहि ब्रूसैषीमहि। लुङि परस्मैपदपक्षे अबूब्रूसत् अबूब्रूसताम् अबूब्रूसन् अबूब्रूसः अबूब्रूसतम् अबूब्रूसता अबूब्रूसम् अबूब्रूसाव अबूब्रूसाम आत्मनेपदपक्षे
अबु अबु अबुब्रूसत अबुब्रूसाताम् अबुब्रूसन्त अबुब्रूस नैव सम्यगेव अबुब्रूसथाः अबुब्रूसाथाम् अबुब्रूसध्वम् अबुब्रूसे अबुब्रूसावहि अबुब्रूसामहि लृङि परस्मैपदपक्षे अब्रूसयिष्यत् अब्रूसयिष्यताम् अब्रूसयिष्यन् अब्रूसयिष्यः अब्रूसयिष्यतम् अब्रूसयिष्यत अब्रूसयिष्यम् अब्रूसयिष्याव अब्रूसयिष्याम आत्मनेपदपक्षे अब्रूसयिष्यत अब्रूसयिष्येताम् अब्रूसयिष्यन्त अब्रूसयिष्यथाः अब्रूसयिष्येथाम् अब्रूसयिष्यध्वम् अब्रूसयिष्ये अब्रूसयिष्यावहि अब्रूसयिष्यामहि इति इमानि रूपाणि अस्य धातोः भवन्ति। अग्रिमं धातुमादाय बर्हहिंसायामिति अग्रिमे पाठे उपस्थिताः भविष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टुय्यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुल्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र चुरादिप्रकरणस्यास्य अस्माकं क्रमे एषः 18 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।